Please like and subscribe to Nisha's Classics and press the bell icon. श्री गणेशाय नमः। ॐ अस्य श्रीमल्लारी हृदयमन्त्रस्य ब्रह्मा विष्णु महेश्वरा ऋषयः अनुष्टुप् छन्दः श्रीगङ्गामालसायुक्तमल्लारी देवता भूर्भुवस्वः इति बीजं तत्सवितुर्वरेण्यम् इति शक्तिः भर्गो देवस्य धीमहि इति कीलकम् धियो यो न प्रचोदयादित्यस्त्रम् श्रीमार्तण्डभैरवप्रीत्यर्थं मम समस्तपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। ध्यायेन्मार्तण्डरूपम् अचलचलविभुं कोटिसूर्यप्रकाशम् आनन्दं विश्ववन्द्यं सकलजनकरं कर्मधर्मादिनाथम् अश्वं बोधावरूढं परमविरलं श्रीकोटिकन्दर्पदर्पं श्रीमन्मल्लारिराजं विजयजयकरं म्हाळसाकान्तसिद्धम् इति स्तोत्रम्। पूर्वे श्वेताम्बरं देवम् आग्नेयां रुद्रभैरवं दक्षिणे चण्डरूपाय नैऋत्यां क्रोधभैरवं पश्चिमे उन्नतग्रीवं वायव्यां कालभैरवम् उत्तरे सिद्धिं सिद्धान्तम् ईशान्यां शिवकर्पूरम् ऊर्ध्वे कालविरूपाय अम्बरे मल्लहारिणीम् अन्तरिक्षं सदानन्दं यळकोटिस्वरूपिणम् एवम् एकादशं देवं रक्षे त्रैलोक्य सर्वदा विजयी सर्वकामार्थं क्षेत्रपालमहीपते भ्रुवोर्मध्ये तु ओङ्कारं द्विदले सहस्रभावनः नेत्रे त्रिपुरान्तको देवो नासिके कामहारकः मुखे मुमुक्षनाथाय कण्ठं कर्मकलामृतः हृदयं हरिलिङ्गाय स्कन्धे कर्महरिप्रियं पृष्ठे प्रलयरुद्राय उदरे उदयार्कजं मध्ये रक्षतु कारार्थी नाभि नारदगायते गुह्यं गुरुपथात्माय जङ्घे जीवप्रदोवतु जानुमण्डलजानाथ पदप्रासादप्राप्तये अङ्गुष्ठे सर्वतीर्थानि सर्वाङ्गे परमेश्वरः एवमङ्गेषु दिव्यस्य मार्तण्डस्वरूपिणं प्रथमं काशीनाथाय द्वितीयं पञ्चलिङ्गयो तृतीयं प्रेमलिङ्गाय चतुर्थं देवरूपिण्ये पञ्चमं पञ्चप्राणाय षष्ठं षड्भुजक्षेमकं सप्तमं सपाकं सिद्धि अष्टमं अम्बिकाप्रियं नवमं नागनाथं च दशमं शोषहारकम् एकादशं महारुद्रं द्वादशं ज्योतिर्लिङ्गयो त्रयोदशं त्रियोगी च चतुर्दशं भुवनत्रयं पञ्चदशं मण्डलं पूर्वं षोडशं च समाधिने सप्तदशं गुह्यरूपम् अष्टादशं च अब्जकम् नवदशं नैसर्गिकदेवी तन्नो देवी प्रसन्नता एकोनविंशतिनामानि विश्वम्भरस्वरूपस्य ज्ञानसिद्धिर्भवेत्प्राप्ति एकादशं जपञ्जले श्मशाने दशवारं च सप्तवारं पठेन्नरः सर्वपगो भवेत्हानि संग्रामे विजयी भवेत् अश्वत्थं बिल्वं मन्दारं चन्दनं धातुपञ्चकं श्यामा सुगन्धिकादम्बा नववारं पठेत् सुखम् मन्त्रसिद्धिर्नवरात्रेण अष्टरात्रं च दैवतम् पञ्चरात्रे जनवश्यं त्रिरात्रं त्रिसमाहितः द्विरात्रं व्याघ्रसर्पाणां मोहनं मन्त्रमालिका एवं हृदयं मार्तण्डं पाठं शुभकुलं जयः मार्तण्डक्षेत्रमान्यो वा कर्मधर्मसुखोऽवहम्
एवं विशान्ति ते कार्यं मार्तण्डरूपदर्शिनं भावार्थतारको देव परब्रह्मस्वरूपिणीम् इति श्रुतिस्मृतियोगार्णव श्रीमार्तण्डावतारप्रोक्तम् ईश्वर पार्वती संवादे श्रीमल्लारी हृदय सम्पूर्णम्।